श्रीगणेशाय नमः। ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमानदेवता। ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः। श्रीगरुड उवाच अथ ध्यानम् प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभम् दंष्ट्राकरालवदनम् भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रम् नारसिंहमहाद्भुतम् अत्युग्रतेजो वपुषम् भीषणं भयनाशनम्। पश्चिमङ्गारुडं वक्त्रम् वक्रतुण्डं महाबलम् सर्वनागप्रशमनम् विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रम् कृष्णं दीप्तं नभोपमम् पातालसिंहसवेतालो ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम्। जघानशरणं तस्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं ध्यायन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि ध्यायन्तं भजाम्यहम्। प्रातासनोपविष्टन्तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटैरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुं संहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नारसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्छन्दः पञ्चमुखवीरहनुमानदेवता। हनुमान् इति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकम्
श्रीरामदूत हनुमत्प्रसारसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्याम् नमः। हृदयाय नमः। ॐ रुद्रमूर्तये तर्जनेभ्याम् नमः। शिरसे स्वाहा। ॐ वायुपुत्राय मध्यमाभ्याम् नमः। शिखायै वषट्। ॐ अग्निगर्भाय अनामिकाभ्याम् नमः। कवचाय हुम्। ॐ रामदूताय कनिष्ठिकाभ्याम् नमः। नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्याम् नमः। अस्त्राय फट्। अथ ध्यानम्। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणम् त्रिपञ्चनयनम् दैदीप्यमानम् रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलम् खट्वाङ्गम् पणिभूरुहम् दशभुजम् सर्वारिवीरापहम्। ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीवनि सञ्जीवित अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहितरामवरप्रदाय षट्प्रयोग अगमपञ्चमुख वीरहनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय लुं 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 आकर्षितसकलसम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय थं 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 शत्रुस्तम्भनाय स्वाहा। ॐ टं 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 कूर्ममूर्तये पञ्चमुखवीरहनुमते परयन्त्र परतन्त्र उच्चाटनाय स्वाहा। ॐ कं खं गं घं गं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं लं क्षं स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखहनुमते टं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखहनुमते करालवदनाय नारसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुखहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजन निर्वाहकाय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीरहनुमते स्वाहा। भूतप्रेतपिशाच ब्रह्मराक्षस
शाकिनी डाकिनी अन्तरिक्षग्रह परयन्त्र परतन्त्रोच्चाटनाय स्वाहा सकलप्रयोजननिर्वाहकाय पञ्चमुखवीर हनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रम् सर्वशत्रुनिवारणम् द्विवारं तु पठेन्नित्यम् पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन्नित्यम् सर्वसम्पत्करं शुभम् चतुर्वारं पठेन्नित्यम् सर्वरोगनिवारणम् पञ्चवारं पठेन्नित्यम् सर्वलोकवशङ्करम् षड्वारं च पठेन्नित्यम् सर्वदेववशङ्करम् सप्तवारं पठेन्नित्यम् सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन्नित्यम् राजभोगमवाप्नुयात् दशवारं पठेन्नित्यम् त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन्नित्यम् सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। श्रीसुदर्शनसंहितायाम् श्रीरामचन्द्रसीता प्रोक्तम् श्रीपञ्चमुखहनुमत्कवचम् सम्पूर्णम्।